पुष्पवान् प्रजावान् पशुवान् भवति अपां पुष्पम् पुष्पवान् भावान् पशुवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्निरायतनं वेद आयतनवान् भवति हा भोः अग्निरायतनम् आयतनवान् भवति यदेवं वेद योपमायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति सो वै तपन्नपामायतनम् आयतनवान् भवति ओमस्य तपत आयतनं वेद आयतनवान् भवति तत आयतनम् आयतनवान् भवति यदेवं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति नक्षत्राणि वा अपाभायतनम् आयतनवान् भवति या नक्षत्राणां वा अपाभायतनम् आयतनवान् भवति यः पर्जन्यस्य आयतनं वेद आयतनवान् भवति वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्य आयतनं वेद आयतनवान् भवति आपो वै संवत्सरस्य आयतनम् आयतनवान् भवति एवं वेद योऽप्सु नाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति ब्रह्मा ॐ दद्वायुः ॐ दधात्मा ॐ दत्सत्यम् ॐ दत्सर्वम् ॐ दत्पुरोर्नमः अन्धश्चरति भूदेश गुहायां विश्वमूर्तिषु त्वयि रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वन्दताप आपो ज्योतिरसोऽमृतं ब्रह्मभोर्भुवस्सुवरो ब्रह्मवर्चसेन मे सन्दिष्टस्व यज्ञस्यर्थपरसन्दिष्टस्व पते यज्ञ नम उपते नमः देवस्यत्वादवितुः प्रसवैत्यस्य वर्षमादत्ते प्रसवोत्ये अश्विनोर्बाहुभ्यामित्याह अश्विनो हि देवानामध्वर्यो आस्ताम् ओष्ठास्ताभ्यामित्याहयत्ये यो वा ओषधीः पर्वशो वेद नैनाः सहिनस्ते प्रजापतिर्वा पर्वशो वेद स एना नहि नस्ते अश्वमनुष्या बर्हिरच्छैते प्राजापत्यो वाश्वस्य योनित्वाय ओषधीनामहि पुंसायै हरिः ॐ श्रीमदखिलभूमण्डलालङ्कारत्रयस्त्रिकंसचत्वारि देवता सेवितः श्रीकामाक्षी देवी सनाथ श्रीमदे काम्बराध श्रीमहादेवी सनाथ श्रीहस्तिनाथ साक्षात्कार परमाधिष्ठान सत्यमृतनामान्वित काञ्ची दिव्यक्षेत्रे शारदा
दुन्दलितमणीषिमण्डलानाम् अनवरताद्वैतविद्याविनोदर्शिकानाम् निरन्तरानन्तदेवतशान्तिभूम्नाम् सकलभुवनचक्रप्रतिष्ठापकश्चैचक्रविख्यातयशालङ्कृतानाम् विघ्नपाषण्डघण्टमण्डपोद्घाटनेन प्रतिष्ठापकाचार्याणाम् श्रीमत्परमहंसपरिव्राजकाचार्यवर्यश्रीमज्जगद्गुरु भगवत्पादाचार्याणाम् अधिष्ठाने सिंहासनाभिषिक्त श्रीमच्चन्द्रशेखरेन्द्र सरस्वती श्रीमातानाम् अधिष्ठाने सिंहासनाभिषिक्त श्रीमज्जिगेन्द्र सरस्वती श्रीमातानाम् अन्तेवासिवर्य श्रीमच्छङ्कर जयेन्द्र सरस्वती श्रीमातानाम् शरणनयनयोः सविनयं सप्रश्रयं साञ्जलिबन्धं च अनेककोटिप्रणामानि समर्पयामः। आनन्दो ब्रह्मे दिव्यजानात् आनन्दाध्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्तपि संविशन्तीति शैशाभाद्भवीवारुणी विद्या परमे व्यामन्प्रतिष्ठिता एवं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवत् श्रीचन्द्रशेखरं प्रणमामि मुदान्वहम् भोगमोक्षप्रदायकं प्रत्यक्षं शङ्करं वन्दे श्रीगुरुविजयेन्द्रसरस्वती सर्वमङ्गलधायिनी विजयेन्द्रगुरोर्भ्यः पादुकां प्रणमाम्यहम्। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोहिणां अधगे सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तो पुनः पुनः। शङ्कराय नमस्तुभ्यं मङ्गलाय नमोऽस्तु ते। धन्वनां पतगे नित्यमह्नानां पतगे नमः। ॐ नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। ॐ नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं सुखं गौडपदं महान्तं गोविन्दयोगेन्द्रमथाश्च शिष्यं श्रीशङ्कराचार्यवधाश्च पद्मपादं च हस्तावलकं च शिष्यं तं तोडकं वार्धिककारमण्यानस्मद्गुरोन् सन्ततभानुतोऽस्मि। ॐ मेधादेवी जुषमाणान आगाद्विश्वासी भद्रासुपणस्य वाडा त्वया जुष्टानदमाना दुरुक्तान् बृहद्वदेव विदधे सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मागतश्रीऋतत्वया त्वया जुष्टश्चित्रं विन्दते वसुधानो जुषस्त्वद्रिवणानमेधे मेधां मगिन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उभावाधत्तां पुष्करस्रजा अप्सरासु जगा मेधा गन्धर्वेषु जगन्मनः देवी इं मेधा सरस्वती सा वा अं मेधा सुरभिर्जुषदाति स्वाहा आमा अं मेधा सुरभिर्विश्वरूपा
हिरण्यवर्णा जगदे च कन्या ऊर्जस्वदेपकसा पिन्वमाणा सा मां मेधां मयि प्रजां मघेन्द्रगिन्द्रगं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु सद्गुरुचरणारविन्दाभ्यां नमः अनेककोटिप्रार्थनाः समर्पयामि सद्गुरुचरणारविन्दाभ्यां नमः।